ॐ ॐ ॐ पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्ष्य ननु कुर्याम विश्वं शान्तिसमन्वितम्। नमो नमः। मम नाम किरणः। अहं सान् रमोन् संस्कृतकेन्द्रस्य कार्यकर्ता अस्मि। मासिकभाषणमाला शृङ्खलाम् अधिकृत्य अद्य आयोजिते कार्यक्रमे भवतां सर्वेषां हार्दं स्वागतम् अस्ति। आदौ फ्रीमाण्ट् संस्कृतकेन्द्रस्य कार्यकर्त्रीं मनोज्ञा भगिनीं गीताध्यानश्लोकान् गातुम् आह्वयामि। नमस्ते मनोज्ञा भगिनी। नमस्ते। ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीम्। नमोऽस्तु ते व्यासविशालबुद्धे फुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयः प्रदीपः। प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। सर्वोपनिषदो गावो दोग्धा गोपालनन्दनः पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महत्। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला। अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तकः केशवः। पाराशर्यवचः सरोजममलं गीतार्थगन्धोत्कटं नानाख्यानककेसरं हरिकथा सम्बोधनाबोधितम्। लोके सज्जनषट्पदैरहरहः पेपीयमानं मुदा
भूयात् भारतपङ्कजं कलिमल प्रध्वंसि न श्रेयसे मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततत्कतेन मनसा पश्यन्ति यं योगिनः यस्यान्तं न विदुःसुरासुरगणाः देवाय तस्मै नमः देवाय तस्मै नमः। धन्यवादः मनोज्ञा भगिनी। अग्रे अद्यतनभाषणकार्यक्रमस्य वक्तुः परिचयं कारयितुं सेण्ट्रल् व्याली संस्कृतकेन्द्रस्य कार्यकर्त्रीं कल्याणी भगिनीं निवेदयामि। नमस्ते कल्याणी भगिनी। नमो नमः। अयं मोदकरः विषयः यत् अद्य भगवद्गीता मानवसौभाग्यदीपिका इति अंशम् अधिकृत्य अस्मान् बोधयितुं प्रेमकुमार रालबण्डी महोदयः समागतः अस्ति। प्रेमकुमार महोदयः दशाधिकवर्षेभ्यः अमेरिकादेशे संस्कृतभारत्याः कार्यकर्ता अस्ति। सम्भाषणशिबिरेषु संस्कृतम् अधीत्य तत्परं संस्कृतप्रचारकार्यमपि आरब्धवान्। संस्कृतकाव्येषु शास्त्रवाङ्मये च अभिरुचिमान् अयम् अधुना संस्कृतभारत्याः प्रौढशिक्षणविभागे संयोजनकार्यं करोति। स्वागतं महोदय। भवतः भाषणं श्रोतुं वयं सर्वे उत्सुकाः स्मः। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। संस्कृतबान्धवान् सर्वान् नमस्करोमि। भगवद्गीताम् अधिकृत्य मम चिन्तनं किञ्चित् वक्तुम् अवसरः लब्धः इत्यनेन महतीं धन्यताम् अनुभवामि। बहुभिः महानुभावैः शास्त्रज्ञैः गुरुभिः च बहुधा व्याख्यातपूर्वा एव गीता। अहं तु साधारणः गृहस्थः। मम मतिः वा भाषा वा सीमिता एव वर्तते। अध्ययनमपि अल्पमेव। तथापि अस्मिन् महति कार्ये मम कुतः प्रवर्तनमिति चेत् एतेन भाषणप्रयत्नेन मम बोधः एव परिष्कृतः भवतु इत्येव आशयः अत्र। एतदर्थं वाक्यसज्जीकरणसमये पुनः पुनः अपि भगवतः पुण्यवचांसि पठितुं स्मर्तुं च तेषां विषये चिन्तनं कर्तुमपि अवसरः लब्धः इति मम भाग्यमित्येव वदामि। तर्हि अत्र प्रस्तुतस्य विषयस्य शीर्षिका भवति भगवद्गीता मानवसौभाग्यदीपिका इति। तर्हि अत्र दीपिका इति कुतः स्वीकृतम् एतत् पदम् इति चेत् दीपिका इति शब्दस्य तु प्रकाशिका इति अर्थः भवति। इत्युक्ते या विद्यमानं वस्तु प्रकाशयति सा दीपिका भवति। यदि किमपि वस्तु अस्पष्टं दृश्यते अथवा तत्र गाढान्धकारः एव अस्ति चेत् तत्र न दृश्यते एव। तत् समीपं यदि वयं प्रकाशमानयामः तर्हि तत्र महान् लाभः एव भवति किल अस्माकं। तर्हि अस्मिन् अर्थे दीपिकायाः उपकारः
वस्तुस्थितिज्ञाने भवति। यस्य भावः न ज्ञातः अन्यथा गृहीतः वा भवति तस्य परिचयं सम्यक् कारयति दीपिका। अतः एव व्याख्यानग्रन्थानां टीकानां च दीपिका इति नाम श्रूयते शास्त्रेषु। अत्र तु वयं किं प्रतिपादयामः इति चेत् मानवसौभाग्यदीपिका इति भगवद्गीतां प्रतिपादयामः। कुतः एवं प्रतिपादनम् इति चेत् मानवजीवने यत् भाग्यं भव्यं भाग्यं वर्तते, यत् वैभवं वरीवर्तते, तस्य प्रकाशनं गीतायां भगवान् करोति। कुतः दीपिकायाः अपेक्षा भवति इति चेत् विद्यमानं द्रष्टुं यथावत् अनुभवितुं वा वयं न क्षमाः इति वयम् उत्तरं प्राप्नुमः। एतत् सर्वं किञ्चित् वयं विवेचयामः। अत्र कथम् एवं भवति इति चेत् वयं जानीमः एव, अर्जुनविषादयोगेन गीतायाः आरम्भः भवति। अर्जुनस्य विषादः कुतः उत्पन्नः इति चेत् सः किङ्कर्तव्यमूढः अभवत्। पाण्डवमध्यमः रणरङ्गे किं करवाणि इति अज्ञात्वा विषीदति इति वयं जानीमः। क्षत्रियस्य तु धर्मयुद्धं विहितमेव कार्यं, तथापि स्वजनान् प्रतिपक्षे दृष्ट्वा अर्जुनः प्रवृत्तं सर्वमपि विस्मरति इव दृश्यते। कौरवाणां यः द्वेषः आसीत्, तैः कृतः यः छलः आसीत्, परिहाराय ये सन्धिप्रयत्नाः कृताः आसन्, तान् सर्वान् अपि सः विस्मृतवान् इति एवं प्रतिभाति। कर्तव्यं सः विस्मृत्य अधैर्यं प्राप्य विषीदति अर्जुनः। तस्य हस्तात् तत् यशोमूलं यत् गाण्डीवं वर्तते तदपि संसृते इति पश्यामः वयम्। अनन्यगतिकतया सः श्रीकृष्णस्य शिष्यः भवति, तं शरणं व्रजति। ततः आरभ्यते गीतोपदेशः। इतीयं भूमिका तु अस्माकं सुपरिचिता एव। अत्र अर्जुनः अस्माकं मानवानां सर्वेषामपि प्रतिनिधिः इत्यपि वयं श्रुतवन्तः एव स्याम। कथम् इति चेत् वयमपि यत् ज्ञातं तत् विस्मरामः बहुधा। अस्माकं शक्तिं न स्मरामः। यदा विषमपरिस्थितिः काचित् उत्पद्यते, न्यूनताम् अनुभवामः बहुधा। तस्मात् अस्माकं दुःखं भवति। अतीतस्य विषये असन्तृप्तिः, भविष्यतः विषये भीतिः इति साधारणविषयाः एव, अस्माकं साधारण अनुभवाः। अस्माकं कथं मम भाग्यं भविष्यति, सौभाग्यं वा दौर्भाग्यं वा इति शङ्का अपि अस्मान् असकृत् बाधते। अस्याः स्थितेः परिष्करणाय वयं बहून् उपायान् आश्रयामः। अर्थसम्पादनेन अस्माकं भावि जीवनस्य रक्षां साधयितुं प्रयतामहे इत्येवं सर्वं वयं जानीमः एव। तत्र एकं सुभाषितं भवन्तः स्मरन्ति प्रायः। भोगे रोगभयं, कुले च्युतिभयं, वित्ते नृपालाद्भयं, माने दैन्यभयं, बले रिपुभयं, रूपे जराया भयं, शास्त्रे वादिभयं, गुणे खलभयं, काये कृतान्ताद्भयं, सर्वं वस्तु भयान्वितं भुवि नृणां वैराग्यमेवाभयम् इति अत्यन्तं प्रसिद्धं सुभाषितम् अस्ति। एवं सर्वत्रापि वयं भीतिमेव अनुभवामः। तर्हि कः भीतेः परिष्कारः इति चेत् वैराग्यमेव इति अस्मिन् श्लोके, अस्मिन् सुभाषिते उच्यते। परन्तु वयं सर्वमपि त्यक्त्वा पूर्णतः वैराग्यम् आश्रयितुं शक्नुमः किम् इति प्रश्नः। तर्हि तत् न सम्भवति किल। सर्वेषामपि वैराग्यं न भवितुम् अर्हति। अत्र किं करणीयम् इति चेत् तर्हि सम्यक् अवगमनम्, अस्माकं वस्तुस्थितेः सम्यक् अवगमनमेव अत्र कार्यम् इति विद्वांसः वदन्ति।
वेदान्तशास्त्रे या उपमा उक्ता रज्जुसर्पभ्रान्तिः इति, तत्र सा उपमा तु प्रसिद्धा एव। प्रकाशस्य न्यूनतायां रज्जौ सर्पः दृश्यते, भयमपि सञ्जायते तेन। दीपे आनीते तु यथार्थज्ञानोदयेन भीतिः शाम्यति इति वयं जानीमः। तथैव बहुशः वयं जीवनं यथा तथं न पश्यामः। स्वविषये एव अन्यत् अयथा ज्ञानम् अस्माकं भवति। तर्हि परेषां विषये किं वक्तव्यम्? एतेन कारणेन वयं बहुधा भीतिं प्राप्नुमः। अस्माकं अर्जुनस्य या स्थितिः अस्ति विषादः इति, तादृशी स्थितिः बहुशः सम्पद्यते एव। तर्हि अत्र यथा अर्जुनम् उपदिष्टवान् भगवान् मित्रवात्सल्येन, तथैव तं प्रतिनिधीकृत्य अस्मान् सर्वान् अपि उपदिशति इति वयं जानीमः। तर्हि अत्र गीतायाः दीपिकात्वविषये वयं किञ्चित् विवेचयामः इति अत्र मम प्रयत्नः भवति। तर्हि एतदर्थं किञ्चित् प्रदर्शनमहं सज्जीकृतवान्। तेन मुखेन वयं चिन्तनम् अग्रे सारयामः। अत्र मानवस्य प्रश्नाः तु भवन्ति एव। अहं कः, अहं कुतः आगतः, एते मम बान्धवाः के, मम गतिः का इत्यादिकं इत्यादयः बहवः प्रश्नाः अस्माकं भवन्ति असकृत्। अस्माकं विषये एव न, विश्वस्य विषये अपि वयं प्रश्नान् वहामः। अस्य विश्वस्य उत्पत्तिः कथम् अभवत्, प्रयोजनं किम् अस्याः सृष्टेः, जीविनां सर्वेषामपि गतिः का इत्यादयः प्रश्नाः अपि भवन्ति। परन्तु एतेषां प्रश्नानाम् उत्तरसाधनाय अस्माकं समयः न भवति। वयं प्रश्नान् प्राप्यापि तान् विस्मृत्य एव वयम् अग्रे सरामः, यतः अन्यानि कार्याणि बहूनि सन्ति इति। एतेषां प्रश्नानाम् उत्तरम् अज्ञात्वा अपि अस्माकं जीवनं चालयितुं वयं समर्थाः भवामः इति भवति। परन्तु कदाचित् एवं एतादृशी स्थितिः आयाति यत्र वयं प्रश्नानाम् उत्तरं साधयित्वा एव अग्रे गन्तुं शक्नुमः। उदाहरणार्थम् अस्माकं सर्वेषामपि मनः चञ्चलं भवति। यः निर्णयः स्वीकृतः तस्मिन् विषये दृढता न भवति। कदाचित् वयं हर्षं प्राप्नुमः, अकारणेन इव खेदं प्राप्नुमः। कुतः एवं भवति? अनिच्छन्तः अपि वयं दुष्कर्म कुर्मः, इच्छन्तः अपि यत् करणीयं तत् विस्मरामः। इत्येवं रीत्या अस्माकं बहवः क्लेशाः भवन्ति। तर्हि यदा अस्माकम् अनुभवः वर्धते, तत्र माण्डुक्योपनिषदि यथा उक्तं, परीक्ष्य लोकान् कर्मचितान् ब्राह्मणो निर्वेदमायाति इति। तर्हि सर्वेषामपि जीवने तादृशी स्थितिः आगच्छति यत्र वयं वस्तुस्थितिः का, किमर्थम् एतत् सर्वं प्रचलति इति बृहतः प्रश्नानां विषये वयं चिन्तनम् अवश्यमेव करणीयम्, अस्माभिः चिन्तनं करणीयमेव भवति। तर्हि एतादृशी स्थितिः यदा भवति तर्हि तत्र वस्तुप्रकाशिकारूपेण भगवद्गीता अस्माकम् उपकारं करोति इति। द्वितीय अध्याये एव भगवान् एवं वदति, नासतो विद्यते भावः नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तस्त्वनयोस्तत्त्वदर्शिभिः अविनाशि तु तद्विद्धि येन सर्वमिदं ततं विनाशम् अव्ययस्यास्य न कश्चित् कर्तुमर्हति इति। इत्येवम् अस्माकं यः वस्तुस्थितिः अस्माकम् अस्ति तां वस्तुस्थितिं प्रकाशयति भगवान्। तर्हि अहम् आत्मा सनातनः, मम अवधिः नास्ति इति, मम नाशः नास्ति इति वयं ज्ञातुं शक्नुमः एतैः वचनैः। एवं मम एव न, सर्वेषामपि भूतानाम् एतदेव
वास्तविकं रूपम् इति जानीमः। तर्हि यः अन्यानि भूतानि अपि अत्र ईशोपनिषदि यथा उक्तं यस्मिन् सर्वाणि भूतानि आत्मैवाभूत् विजानतः तत्र को मोहः कः शोकः एकत्वम् अनुपश्यतः इति। तर्हि एतादृशं ज्ञानं यः प्राप्तवान् तस्य भीतिः न भवति। द्वितीयाद्वै भयम् इति उच्यते किल, अतः भीतिं सः त्यजति, सन्तोषेण वर्तुम् अर्हति इति वयं जानीमः। एवं रीत्या दीपिका भवति अस्माकं भगवद्गीता। परन्तु यदि अहम् आत्मस्वरूपः अविनाशी अस्मि, तथापि अहं किमर्थम् अपूर्णत्वम् अनुभवामि? यदि आत्मा सर्वव्यापी अस्ति तर्हि पूर्णः अस्ति आत्मा, तर्हि मम दुःखं किमर्थं भवति, दुःखं किमर्थं न शाम्यति इत्येवं रूपेण बहवः प्रश्नाः व्यवहारे तु आगच्छन्ति एव। अत्रापि भगवद्गीता अस्माकं दीपिका भवति। नित्यानुभवं यद् अस्ति अस्माकं प्रतिदिनं यः अनुभवः अस्ति तस्य अपि च वस्तुस्थितेः मध्ये सुमहान् तत्र भेदः वर्तते, अन्तरं बहु वर्तते। तर्हि किं कुर्याम् इति यदा वयं किं कर्तव्यमूढाः भवामः, पुनः तत्रापि भगवद्गीता अस्माकं दीपिका भवति। दीपिका इति शब्दस्य अधुना द्वितीयः अर्थः यः अस्ति प्रेरिका उत्तेजिका इति दीपिका शब्दस्य अत्र अर्थः कल्पनीयः। क्लैब्यं मास्मगमः पार्थ नैतत्त्वय्युपपद्यते क्षुद्रं हृदयदौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप इति भगवतः कृष्णस्य वचनेन वयम् उत्थापिताः भवामः। तर्हि प्रयत्नम् अवश्यं कुरु इति भगवान् अस्मान् प्रेरयति, कर्तव्यं दर्शयति। अस्मिन् अर्थे दीपिका इति शब्दः अन्वयं प्राप्नोति। तर्हि अन्यः अपि विषयः, इदानीन्तन अनुभवः अत्र अस्ति, वस्तुस्थितिः तु दूरे कुत्रचित् वर्तते। तर्हि अहम् इतः वस्तुस्थितिं कथं प्राप्नोमि, अहं कथं गच्छामि तत्र इति यदि अस्माकं सर्वेषां यः प्रश्नः भवति, तस्यापि उत्तरं ददाति भगवद्गीता। अस्मिन् अर्थे भगवद्गीता दीपिका पुनः भवति मार्गदर्शिका इति रूपेण। तर्हि अत्र भगवतः पुनः कर्तव्यबोधनं भवति। तस्माद् अज्ञानसम्भूतं हृत्स्थं ज्ञानासिनात्मनः चित्वैनं संशयं योगम् आतिष्ठ उत्तिष्ठ भारत इति। तर्हि योगम् आश्रित्य त्वं तत्र वस्तुस्थितिं प्रति अवश्यं गन्तुम् अर्हसि इति भगवान् तत्र भगवद्गीतां मार्गदर्शिकारूपेण तत्र उपदिशति। तर्हि वस्तुस्थितिदर्शनम् अपि च प्रयत्नाय प्रेरणं, मार्गदर्शनमपि, एतेषु त्रिषु अर्थेषु दीपिका इति वयं गृह्णीमः भगवद्गीतां। तर्हि अस्मिन् विषये किञ्चित् अग्रे चिन्तयामः। अधुनातनः यः अनुभवः अस्ति, इदानीन्तन अनुभवः अस्माकं स्वभाववशः एव अस्माकम् अनुभवः भवति। इत्युक्ते यथा अस्माकं स्वभावः अस्ति तथा अस्माकम् अनुभवः इति वयं जानीमः। तर्हि गीतायाम् अस्य निरूपणं प्रकृतिः इत्यनेन पदेन क्रियते। उदाहरणार्थं न हि कश्चित् क्षणमपि जातु तिष्ठत्यकर्मकृत् कार्यते ह्यवशः कर्म सर्वः प्रकृतिजैर्गुणैः इति एकः श्लोकः। तत्र प्रकृतिः अस्मान् नियमयति अवश्यं कर्तुम् इति भगवान् स्पष्टीकरोति। तत्र साधारणजनाः एव न, ज्ञानवान् अपि सदृशं चेष्टते स्वस्याः प्रकृतेः ज्ञानवान् अपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति इति भगवान् वदति। तर्हि एषा प्रकृतिः यः अस्ति तस्य परिष्कारः एव अत्र अस्माभिः करणीयं कार्यम् इति
एतेन वयं ज्ञातुं शक्नुमः। तर्हि योगः इति यः मार्गः उपदिष्टः प्रकृतिपरिष्काराय साधनाभूतः मार्गः एव सः योगः इति वयम् एतेन ज्ञातुं शक्नुमः। तर्हि प्रकृतेः बाह्यविवेचनम् अपि भवति, आन्तरविवेचनमपि भवति। अत्र बाह्यविवेचने कथं प्रकृतेः व्यक्तीकरणं भवति चेत् रागद्वेषौ इति भगवान् उपदिशति। तत्र इन्द्रियस्य इन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोः न वशमागच्छेत् तौ हि अस्य परिपन्थिनौ इति। अत्र शाङ्करभाष्यम् अस्माकम् उपकरोति। या हि पुरुषस्य प्रकृतिः सा रागद्वेषपुरस्सर एव स्वकार्ये पुरुषं प्रवर्तयति, तदा स्वधर्मपरित्यागः परधर्मानुष्ठानञ्च भवति। यदा पुनः रागद्वेषौ तत् प्रतिपक्षेण नियमयति तदा शास्त्रदृष्टिरेव पुरुषः भवति, न प्रकृतिवशः इति। एवं रीत्या रागद्वेषौ अस्माकं परिपन्थिनौ इति यदि वयं पश्यामः, तयोः वशम् अगत्वा शास्त्रं यदि वयं प्रमाणत्वेन स्वीकृत्य अग्रे सरेम तर्हि अस्माकं प्रकृतेः परिष्कारः अवश्यं भवति इति। अतः भगवान् उपदिशति तस्मात् शास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुम् इहार्हसि इति। तर्हि एतेन मार्गेण प्रकृतेः बाह्यविवेचनं कृत्वा रागद्वेषौ परिष्कुर्वन्तः वयम् अग्रे सर्तुं शक्नुमः शास्त्राधारेण इति। एवं बाह्यविवेचनम् उपदिशति भगवद्गीता। तथैव आन्तरविवेचनमपि अस्ति। इत्युक्ते अस्माकं प्रकृतिः त्रिगुणात्मिका वर्तते। तर्हि गुणत्रयविभागं ज्ञात्वा अस्माकं मनस्थितिं सर्वदा अपि परीक्षमाणाः वयं तस्याः प्रकृतेः परिष्कारं साधयितुं शक्नुमः। अत्र यतः भगवान् एवम् उपदिशति ऊर्ध्वं गच्छन्ति सत्त्वस्थाः मध्ये तिष्ठन्ति राजसाः जघन्यगुणवृत्तिस्थाः अधो गच्छन्ति तामसाः इति। अत्र गुणत्रयविभागयोगे बहुधा एतस्य विषयं वदति। अस्माकं सर्वेषु अपि कार्येषु कीदृशः गुणः प्रतिफलति इति वयं परीक्षमाणाः तत्तत् प्रसङ्गे वयं जागरूकतया व्यवहरन्तः अस्माकं प्रकृतेः परिष्कारं साधयितुं शक्नुमः इति। अत्र अन्यः मुख्यः मार्गः उपदिष्टः अस्ति। अस्मिन् विषये युक्ताहारविहारः आश्रयणीयः इति। युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः इति भगवतः उपदेशः। तर्हि सत्त्वगुणसम्पादनार्थमपि तदनुगुणाः आहारविहाराः अस्माभिः अनुसर्तव्याः इति भगवान् तत्र वदति। इत्येवं रूपेण बहुषु प्रसङ्गेषु कथं वर्तनीयम् इति भगवद्गीता अस्मान् उपदिशति। एतेन कारणेन दीपिका अस्माकम् इति भगवद्गीतां वयं वदामः। तर्हि सौभाग्यदीपिका इति शीर्षके उक्तं। तर्हि कानि सौभाग्यानि अस्माकं भगवद्गीता प्रतिपादयति इत्यपि किञ्चित् वयं पश्यामः अग्रे। तर्हि मुख्यविषयः अस्ति अस्माकं बुद्धिः एव अत्यन्तं सौभाग्यभूतं वस्तु इति वयं जानीमः भगवद्गीतायां। यतः बहुवारं भगवान् बुद्धिं प्रशंसति। इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धेः परतस्तु सः इति। तर्हि बुद्धिः अत्यन्तं सूक्ष्मा वर्तते, आत्मज्ञानं प्राप्तुं योग्या वर्तते। अतः सा बुद्धिशक्तिः अस्माकं सौभाग्यम् इति प्रतिपादयति भगवान्। योगः नाम बुद्धेः परिष्कारः एव। यतः भगवान् एवं वदति भक्तानां विषये, तेषां सततयुक्तानां
भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन माम् उपयान्ति ते इति। तर्हि यान् भगवान् अनुग्रहीतुम् इच्छति तेभ्यः बुद्धियोगं सः ददाति इति। एतेन बुद्ध्या युक्ताः वयम् अग्रे सत्तुम् अर्हामः इति। अतः किं किं वदति बुद्धिविषये इति किञ्चित् परिशीलयामः। व्यवसायात्मिका बुद्धिः एकेह कुरुनन्दन बहुशाखाः अनन्ताश्च बुद्धयो अव्यवसायिनाम् इति वदति। तर्हि एकाग्रा बुद्धिः इष्यते अस्माभिः। तदनन्तरं तत्र वदति दूरेण ह्यवरं कर्म बुद्धियोगात् धनञ्जय बुद्धौ शरणमन्विच्छ कृपणाः फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते तस्माद् योगाय युज्यस्व योगः कर्मसु कौशलम् इति एषः श्लोकः अतीव प्रसिद्धः। कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयम् इति। अनन्तरं षष्ठे अध्याये पुनः शनैश्शनैरुपरमेत् बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् इति। इत्येवं रूपेण बुद्धिः अस्माकम् उपकारं करोति। कथम् इति चेत् दृढनिश्चये साधनं भवति बुद्धिः। विवेकं कर्तुं शक्तिं ददाति। कुत्र इति चेत् कार्याकार्ये। अतः तस्मात् शास्त्रं प्रमाणन्ते इत्यत्र यदुक्तं शास्त्रज्ञानार्थम् अस्माभिः बुद्धिः एव साधनं भवति। तर्हि कार्याकार्ये कार्यस्य उद्देशस्य निर्णये कर्मफलविषये अपि विवेकं कर्तुम् अस्माकं उपकारं करोति बुद्धिः। अतः अस्माकं सौभाग्यमस्ति वयं बुद्धिं धरामः इति भगवद्गीता अस्मान् सूचयति। द्वितीयविषयः अस्ति सौभाग्यं किं मानवस्य इति चेत् अत्र अभयं सत्त्वसंशुद्धिः इत्यादि बहून् सुगुणान् भगवान् वदति। एतत् सर्वं दैवी सम्पत् इति वदति। भवन्ति सम्पदं एवं तेजः क्षमा धृतिः शौचम् अद्रोहो नातिमानिता इति दीर्घाम् आवलिम् उक्त्वा सुगुणानाम् एतत् सर्वं सम्पद् भवति इति वदति। दैवी सम्पद् भवति इति। तर्हि तद्विपरीतं भवति आसुरी सम्पत्। अपि च वदति मा शुचः सम्पदं दैवीम् अभिजातोऽसि पाण्डव इति तम् अर्जुनं प्रोत्साहयति भगवान्। तर्हि सुगुणाः एव अस्माकं सौभाग्यमस्ति। अतः एतत् सुभाषितमपि अत्र प्रसिद्धं सुभाषितं स्मर्यते। गुणेषु क्रियतां यत्नः किमाटोपैः प्रयोजनं विक्रीयन्ते न घण्टाभिः गावः क्षीरविवर्जिताः इति। तर्हि गुणानां आसादने एव अस्माभिः अधिकप्रयत्नः करणीयः इति भगवद्गीता अस्मान् उपदिशति। सुगुणाः एव अस्माकं सौभाग्यमिति। षोडशे अध्यायेन एव न परन्तु अन्यत्रापि भगवान् सुगुणानां कीर्तनं बहुधा करोति। भगवत्प्रीतिकराः सुगुणाः इति 12 अध्याये भक्तियोगे स्वभक्ताः कीदृशाः भवन्ति ते कथं भगवतः प्रियाः इत्येवम् अनेन श्लोकसन्दर्भेण भगवान् सूचयति। तत्र सर्वमपि पठितुं समयः न भवति परन्तु एते श्लोकाः अत्यन्तं प्रसिद्धाः। अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च इत्यादिरूपेण समे प्रियः एवं यः करोति सः मम प्रियः अत्यन्तं प्रियः इत्यादिकं भगवान् वदति। अतः सुगुणाः एव मानवस्य सौभाग्यं यतः भगवत्प्रीतिकराः भवन्ति इति वयं जानीमः भगवद्गीतायाम्। अनन्तरं ज्ञानप्राप्तिसाधनमपि सुगुणाः। अन्ततो गत्वा ज्ञानमेव अस्माभिः अवाप्तव्यं। तत् ज्ञानं प्राप्तुं सुगुणाः एव साधनीभूताः सन्ति इति अत्र
त्रयोदशे अध्याये भगवान् वदति अमानित्वम् अदम्भित्वम् इत्यादि श्लोकैः प्रतिपादयति एतद् ज्ञानमिति प्रोक्तम् अज्ञानं यततोऽन्यथा इति। एते सुगुणाः एव ज्ञानप्राप्त्यर्थं योग्याः भवन्ति। अन्यत् यदस्ति तत् विपरीतं यदस्ति तत् अज्ञानाय एव कल्पते इति भगवान् निर्दिशति। एवं रीत्या सुगुणाः अस्माकं सौभाग्यम् इति भगवद्गीता सूचयति। अनन्तरम् अन्यः मुख्यविषयः अस्ति अस्माकं पूर्वजानां यत् चरित्रमस्ति तेषां स्मरणं यत् वयं कुर्मः तद् अस्माकं सौभाग्यम् इति भगवान् सूचयति। तत्र तैत्तिरीयोपनिषदि अपि यान्यस्माकं सुचरितानि तानि त्वयोपास्यानि इति यथा उपदेशः वर्तते। अस्माकं पूर्वजाः ये आसन् तेषां सुचरितानि अस्माभिः ज्ञातव्यानि तद् अस्माकं सौभाग्यम् इति भगवद्गीता सूचयति। उदाहरणार्थं भगवान् स्वयं यद्यपि सः सर्वशक्तिमान् सर्वमपि सर्वं ज्ञानं तस्मादेव प्रवर्तते तथापि श्रीकृष्णः वदति ऋषिभिः बहुधा गीतं छन्दोभिः विविधैः पृथक् इति यदहम् उपदिशामि तद् पूर्वतनाः ऋषयः बहवः अस्मिन् विषये उक्तवन्तः इति तेषां स्मरणं करोति भगवान्। तर्हि पूर्वजानां चरित्रम् अवश्यं करणीयम् इति। तथैव बहुत्र कर्मणैव संसिद्धिम् आस्थिताः जनकादयः इति तत्र जनकराजस्य अपि स्मरणं करोति। एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतम् इति पूर्वजानां चरित्राणि ज्ञातव्यानि। तद् ज्ञात्वा तैः यद् सम्यक् कृतं तद् अनुकुर्वाणाः भवन्तः अग्रे गच्छन्तु इति भगवद्गीता अस्मान् प्रेरयति। अस्मिन् विषये इदानीन्तने लोके एषः विषयः अत्यन्तं महत्त्वभूतः इति अहं चिन्तयामि। यतः वयम् अस्माकं शास्त्राणां विषये शास्त्रज्ञानां विषये भारतस्य बहवः ये तपस्विनः आसन् ये भारतस्य प्रगतिनिमित्तं स्वातन्त्र्यं साधयितुं च ते बलिदानं कृतवन्तः तादृशानां महानुभावानां चरित्राणि अस्माभिः पठनीयानि। तैः यथा त्यागः कृतः अस्माभिः अपि तथैव वर्तितव्यम् इति एतत् किञ्चित् एक्स्टेन्शन् रूपेण अस्य मम मतौ आगच्छति। अतः तद् अत्र उपस्थापयितुम् इच्छामि। चरित्रज्ञानम् अत्यन्तम् आवश्यकं भवति इति। तदनन्तरं एवं भगवान् एव मानवस्य सौभाग्यम् इत्यपि भगवद्गीता सूचयति। कथमिति चेत् अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहम् आदिश्च मध्यं च भूतानाम् अन्त एव च इति। तर्हि भगवान् सर्वैः सह सर्वदा वर्तमानः एव अस्माकं हृदये एव सः स्थितः भवति। तर्हि दूरं कुत्रापि न गन्तव्यम् अस्माभिः सह सर्वदा अपि भगवान् अस्ति एव इति। तर्हि भीतिं त्यक्त्वा मम किं भाग्यं भवति इति या शङ्का भवति अथवा या भीतिः भवति तत्सर्वमपि त्यक्त्वा भगवान् मया सह वर्तते तस्य आशीर्वादः सर्वदा मया सह अस्ति मयि तस्य अनुग्रहः अस्ति इति सर्वदा स्मरन्तः वयम् अग्रे गच्छेम इति। भगवान् अस्माकं सौभाग्यं तत् सिद्धं सौभाग्यं। तदर्थं किमपि न करणीयं भवति। सः अस्ति एव। अहम् आत्मा गुडाकेश सर्वभूताशयस्थितः सर्वेषु भूतेषु अहं स्थितः एव अस्मि इति भगवान् अस्मान् बोधयति। अतः अस्माकं सौभाग्यम् एतस्य उपरि किम् अधिकं भवितुम् अर्हति। भगवान् एव अहं तव इति वदति अहं त्वयि इति वदति। तर्हि तदुपरि किम् अस्माभिः प्राप्तव्यम् इति विवेचनीयं भवति। एवं रीत्या भगवान् एव सौभाग्यमिति ज्ञात्वा वयम् आनन्दम् अनुभवेम। अन्ततः गत्वा एकम् अहं प्रतिपादयितुम् इच्छामि। भगवद्गीता वयम् अन्येषां प्राणिनां सौभाग्यम् इत्यपि वदति। एवम् अत्र किम् आवश्यकम् इति चेत्
त्रैगुण्यविषया वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् इति अत्र उपदेशः। तर्हि निर्योगक्षेमः यः भवति इत्युक्ते स्वार्थविषये यः न चिन्तयति तादृशः जनः अन्येषां प्राणिनां सौभाग्यं भवितुमर्हति। यत्र वयं मम सौभाग्यं कथं भवति, अहं कथं जीवामि इत्यादिकं तस्मिन् विषये अधिकां चिन्ताम् अकृत्वा अन्येषां साहाय्यं कथं करवाणि, अन्येषां सेवां कथं करवाणि इति तथा यः चिन्तयति सः विश्वस्यैव सौभाग्यं भवति इति भगवद्गीता अस्मान् सूचयति। अत्र कश्चन श्लोकसन्दर्भः तृतीयाध्यायात् कर्मणैव एतं श्लोकं पूर्वमपि उक्तवान्, कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि इति। अत्र लोकसङ्ग्रहः इति उत्तमः शब्दः अस्माभिः सर्वदा स्मर्तव्यः भवति। लोकसङ्ग्रहमेव लक्ष्यीकृत्य अस्माभिः सर्वैः वर्तनीयम् इति। यदि कापि कामना भवेत्, सा कामना लोकसङ्ग्रहविषये एव स्यात् इति भगवान् अस्मान् उपदिशति। यद्यदाचरति श्रेष्ठः इति उपदेशः यः अस्ति, वयं सर्वेपि तत्तत् प्रसङ्गे वयं श्रेष्ठः। अस्माकं परिवारे वयं श्रेष्ठाः, अस्माकं कार्यालये यदा वयं नायकत्वं वहामः तत्र वयं श्रेष्ठाः। तर्हि यत्र यत्र वयं तादृशं स्थानं प्राप्नुमः तत्र तत्र अस्माभिः तथा वर्तितव्यं यथा अस्माकम् अनुकरणेन अन्येपि अग्रे गच्छेयुः तथा इति भगवान् अस्मान् सूचयति। यद्यपि मम किमपि कर्तव्यं नास्ति, तथापि अहं मानवानाम् उत्कर्षार्थम् अहं मम कार्यं करोमि इति भगवान् उत्सीदेयुरमे इमे लोकाः न कुर्यां कर्म चेदहं शङ्करस्य च कर्ता स्याम् उपहन्याम् इमाः प्रजाः इति। तदर्थम् अहं वर्ते इति भगवान् उक्त्वा सक्ताः कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वांस तथा सक्तः चिकीर्षुः लोकसङ्ग्रहम् इति तत्र उपदेशं करोति भगवान्। तर्हि यथा साधारणजनाः स्वलाभं लक्ष्यीकृत्य ते वर्तन्ते, तथा विद्वान् यः कोऽपि स्यात् सः तथैव कार्यं कुर्यात्, परन्तु अन्येषाम् उन्नतिं लक्ष्यीकृत्य इति भगवान् अस्मान् सर्वान् उपदिशति। तर्हि यथा वयम् अन्येषां सौभाग्यं भवेम तथा अस्माभिः वर्तनीयम् इति भगवद्गीतायाः सन्देशः इति मम किञ्चित् चिन्तनं भवतां पुरस्तात् उपस्थापयामि। तर्हि अत्र अन्तिमश्लोकः सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः इति। तर्हि यत्र अस्माकं प्रकृतिं परिष्कुर्वाणाः वयं सर्वभूतहिते यदा वयं रताः भवामः अवश्यमेव वयं भगवन्तं प्राप्नुमः इति भगवतः आश्वासः वर्तते। तर्हि अस्माकं संस्कृतभारती कार्ये ये युक्ताः सन्ति, अस्माकं कार्यम् अस्ति संस्कृतस्य सर्वत्र प्रसारः इति। तर्हि संस्कृतं सर्वेषामपि हितकारकम् इति वयं तया धिया एव वयं एतस्मिन् कार्ये युक्ताः स्मः। तर्हि संस्कृतिः या अस्ति भगवद्गीतया प्रतिपादिता या संस्कृतिः अस्ति, भगवत् संस्कृतिः या अस्ति, तस्याः प्रवाहकरूपेण वयं संस्कृतं पश्यामः। तत् संस्कृतं सर्वत्र वयं विश्वे प्रसारयितुम् उद्युक्ताः स्मः। स्वार्थं विना अस्मिन् कार्ये सर्वदा वयं मिलित्वा प्रयत्नं करवाम इति सर्वान् अहं निवेदयामि। अस्मिन् कार्ये सफलीभवितुम् अस्मान् सर्वान् अपि भगवान् अनुगृह्णातु, अस्मभ्यं शक्तिं ददातु, युक्तिं ददातु, बुद्धियोगेन अस्मान् सर्वान् योजयतु इति
सम्प्रार्थ्य अत्र विरमामि। अन्ते सान् रमोन् संस्कृतकेन्द्रस्य कार्यकर्तारं श्रीनिवासमहोदयं धन्यवादसमर्पणार्थम् आह्वयामि। नमस्ते श्रीनिवासमहोदय। नमो नमः। आशास्महे यत् अद्यतनभाषणस्य विषयः सर्वेभ्यः प्रेरणादायकः इति। संस्कृतं प्रतिदिनं पठेम, येन गीताश्लोकानां पठने अवगमने च गतिवर्धनं प्राप्नुमः। गीतां पठेम, येन अस्माकं जीवनं सन्मार्गं प्रति नयेम। अस्मिन् विषये प्रेमकुमार महोदयः उत्तमरीत्या अस्मान् बोधितवान् इति महते सन्तोषाय महोदयाय हार्दं कार्तज्ञं निवेदयामि। सर्वेभ्यः दर्शकेभ्यः च धन्यवादान् समर्पयामि। एतस्मिन् कार्यक्रमे भागं ऊढ्वद्भ्यः कार्यकर्तृभ्यः च धन्यवादान् समर्पयामि। अधुना शान्तिमन्त्रेण एतं कार्यक्रमं समापयामि। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः।